नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् अरबति अञ्च गोपिकलुडे भगवत्समीप प्राप्ति गोपीजनाय कदिदं नियमावसाने मारोत्सवम् त्वमदसादयितुम् प्रवृत्तः सान्द्रेण चान्द्रमकसा शिशिरीकृताशे प्रापूरयो मुरळिकाम् यमुना वनान्दे सम्मूर्चनाभिरुदिद स्वरमण्डलाभिः सम्मूर्चयन्दमखिलम् भुवनान् दराळम् तुर्देनुनादमुपकर्ण्य विबो तरुण्यः तत्तादृशम् कमपि चित्तविमोघमाबुः ता गेखकृत्य प्रसक्ताः कान्दोपसेवन परा च सरोरुहाक्ष्यः सर्वम् विसृज्य मुरळीरवमोहि दास्ते कान्दारदेशमयि कान्दतनो समेताः काचिन्निजाङ्गपरिभूषणमाददानाः वेणुप्रणादमुपकर्ण्यकृदार्दभूषाः त्वामागदा ननु तदैव विभूषिताभ्यः एव संरुचिरे तवलोचनाय हारम् निदम्बभुवि काचन दारयन्दी काञ्चीञ्च कण्डभुवि देव समागताम् त्वाम् हारि त्वमात्मजगनस्य मुकुन्द तुभ्यम् व्यक्तम् बबाशैव मुग्धमुखी विशेषाद् काचित्कुचे पुनरसञ्जितकञ्जुलीका व्यामोहध परवदूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयादिभार राज्याभिषेकविदये कलशीधरेव काचिद् गृहात् किल निरेतुमपारयन्त्यः त्वामेव हृदये सुदृढम् विभाव्य देहम् विदूय परचित् माविशन् परमिमा ननुदन्यदन्याका जारात्मना न परमात्मदया स्मरन्द्यो नार्यो गता परमहम् सगदिम् क्षणेन तम् त्वाम् प्रकाश परमात्मतनुम् कदञ्चित् चित्तेवहन्न मृदम् अश्रममश्नुवीय अभ्यागदाभिरभिदो व्रजसुन्दरीभिः मुग्धस्मिधार्द्रवदनः करुणावलोकी विश्वैग हृद्यह पवनेशरोगान् सर्वत्र गोविन्द नाम गोविन्दा गोविन्द गोविन्द नारायणा अखिल गुरो भगवन्नमस्ते। हरे कृष्ण उर्वायुरप्पा नारायण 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 लोकासमस्ता सुखिनो भवन्तु भवता सुखिनो भवन्तु भवता सुखिनो भवन्तु ओह हरे कृष्णा गुरुवाई रप्पा